प्रणदोषितराग्रं स्वाहा। ओम सूर्यनारायणाय नमः। ओम जवागसमसंगासंगस्य उपयुमु महाविति नन्दारे सर्वपाप। बाबू गौतम, नहीं नहीं। पंचदेवा नमस्ते then स्वाहा। पंचदेव नमस्ते तेन स्वाहा। अमंगलत्यादि पंचलोकपालभ्यो नमः। अमुग्रं वीरं महाविष्णुं जलन्तं नृशं भीषं वरदः अमृतं सर्वं। ओम प्रणाय ओम अपानाय स्वाहा। अपानाय ओम ध्यानाय स्वाहा। ओम ध्यानाय ओम उदराय स्वाहा। ओम उदराय ओम सबलाय स्वाहा। ओम समराय ना पक्के दोन पक्के ना। ओम ऋग्वेदाय स्वाहा। ओम ऋग्वेदाय ओम चतुर्वेदाय स्वाहा। ओम चतुर्वेदाय ओम अथर्ववेदाय स्वाहा। ओम अथर्ववेदाय ओम अथर्ववेदाय स्वाहा। अथर्ववेदाय ओम जगन्नाथाय स्वाहा। जगन्नाथाय ओम बद्रीनाथाय स्वाहा। बद्रीनाथाय ओम द्वारिकानाथाय स्वाहा। द्वारिकानाथाय ओम रामेश्वराय स्वाहा। ओम रामेश्वराय नमः। ओम नमः श्री नमः। राम रामचंद्राय स्वाहा। रामचंद्राय ओम राम रामचंद्राय स्वाहा। रामचंद्राय ओम राम रामचंद्राय स्वाहा। रामचंद्राय ओम राम लक्ष्मण ठाकुराय स्वाहा। ओम लक्ष्मण ठाकुराय ओम लक्ष्मण ठाकुराय स्वाहा। ओम लक्ष्मण ठाकुराय ओम सीता देवी ओम सीता देवी स्वाहा। ओम सीता देवी ओम राम लक्ष्मण सीता देवी स्वाहा। राम लक्ष्मण सीता देवी ओम राम लक्ष्मण सीता देवी स्वाहा। राम लक्ष्मण सीता देवी ओम हं हुं हनुमते स्वाहा। ओम हनुमते ओम हं हुं हनुमते स्वाहा। ओम हनुमते ओम हं हुं हनुमते स्वाहा। ओम हनुमते ओम हं हुं हनुमते स्वाहा। ओम हं हनुमते ओम हं हनुमते स्वाहा। ओम श्री हनुमते ओम श्री अष्टदेव लक्ष्मीश पत्नहोरात्रः। ओम हं हनुमते स्वाहा। इदं हनुमते नमः। ओम हं हनुमते स्वाहा। ओम हनुमते नमः। ओम रूपं सुन्दर पुरुषोनि सार्ममिसारां स्वाहा। ओम महालक्ष्मी महामाई ओम श्री। स्वाहा ओम महालक्ष्मी महामाय ओम सिक्का ଦିଟା ଅଣା ହେଇଛି ନା କଣ? ଏଁ ଗୋଟେ ଆଣା ହେଇଛି, ଗୋଟେ ଅଛି ଆଡ଼େ। ଅଛି। ହଁ, ଅଛି। ଓମ ନମଃ ଓମ ଆଶିରାତିରେ ମହା ତଥାସ୍ୟସ୍ତାଦି ଲକ୍ଷ୍ମୀ ଦୋଷಂ ଅହରାତ୍ର ପାତ୍ରାଣୀ ओम रूपं ममेशानं सर्वलोकमैशानं स्वाहा ओम महालक्ष्मी महामाय नमः ओम श्री अष्टदेवलक्ष्मी जगत्प्रभुनाथ। ओम महालक्ष्मी महामाय नमः ओम उत्तिष्ठ। भगवती देवी स्वाहा ओम दुर्गाय नमः ओम उत्तिष्ठ बीजं भयम समुपस्थितम् ओम जलशकमशकं दुर्गे भगवती देवी स्वाहा ओम दुर्गाय नमः ओम अम्बे ओम मालिके नमः षष्ठश्लोकसुपदिकाः कण्ठलवासिनी स्वाहा ओम ओम अम्बिकाय ओम अम्बे ओम मालिके नमः नारायणी ओम नमस्ते स्वाहा ओम नमो नारायणी भगवती देवी नाम ओम सर्वमंगल मंगले शिवे सर्वार्थ साधिके शरण्य त्र्यंबकादि गौर्यादि नारायणी नमस्ते स्वाहा ओम ईश्वरताय नमः ओम सर्वमंगल मंगले शिवे सर्वार्थ साधिके शरण्य त्र्यंबकादि गौर्यादि नारायण नमस्ते स्वाहा ईश्वरताय नमः ओम शरणागत दिनाथ परित्राण परायणी सर्वसात हरे देवी नारायणी नमस्ते नारायणी ओम भगवती देवी स्वाहा ओम भगवती ओम दुर्गा मलवाभ्यां स्वाहा ओम दुर्गा मलवाभ्यां ओम दुर्गा मलवां स्वाहा ओम दुर्गा मलवाभ्यां ओम सुदर्शनाय स्वाहा ओम सुदर्शनाय स्वाहा ओम सुदर्शनाय नमः। ओम उग्रं वीरं महाविष्णुं सर्वतोमुखं नृशं भीषं वरदाः मृतमृतर्वामि स्वाहा। महाकुलिकाय पद्माय महापद्माय च अनंतादि अष्टगुणागदेवताभि स्वाहा अनंतादष्टगुणागदेवता अनंतादष्टगुणागदेवता स्वाहा अनंतादष्टगुणागदेवताभ्य नमः। ईशान्यादि वास्तुदेवं एकाशी वास्तुदेवताभ्य स्वाहा ओम ईशान्यादि एकादश वास्तुदेवताभ्यो ईशान्या एकादश वास्तुदेवता स्वाहा ईशान्या एकादश वास्तुदेवताभ्यो। चौषुरीजगुणिभ्यः स्वाहा। ओम चौषुरीजगुणिभ्यः ओम चौषुरीजगुणिभ्यः स्वाहा। चौषुरीजगुणिभ्यः ओम स्वस्तिकाय स्वाहा। ओम स्वस्तिभ्यः ओम स्वस्तिकाय स्वाहा। ओम स्वस्तिकाय नमः। ओम सूर्यं समंगार कव्यजीव भ्रूक्रा भव ये प्रसन्न स्वाहा। आदित्याय स्वाहा। आदित्याय नवग्रहोताभ्यो नमः। ओम सूर्य महाग्राय स्वाहा। ओम सूर्य महाग्राय ओम चंद्र महाग्राय स्वाहा। चंद्र महाग्राय मंगल महाग्राय स्वाहा। मंगल महाग्राय बुध महाग्राय स्वाहा। मंगल बुध महाग्राय ओम बृहस्पति महाग्राय स्वाहा। ओम बृहस्पति महाग्राय शुक्र महाग्राय स्वाहा। ओम शुक्र महाग्राय ओम शनिश्चर महाग्राय स्वाहा। शनिश्चर महाग्राय ओम राहु महाग्राय स्वाहा। ओम राहु महाग्राय ओम केतु महाग्राय स्वाहा। ओम केतु महाग्राय नमः। ओम सर्वेभ्यो स्वाहा। ओम सर्वेभ्यो ओम सर्वेभ्यो स्वाहा। सर्वेभ्यो ओम सर्वेभ्यो स्वाहा। ओम सर्वेभ्यो नमो नमः। आमा सर्वेभ्यो नमो नमः। ચાલો કઈ મહાપુર અહીંયા કોણ મહાપુર ହେଲେ ଏଇଠି ଅଛନ୍ତି ମହାପୁରୁ ଜଣ ଧର ଦୀପ ହେରି ଯେ ସେ ଦୀପଡ଼ା ହେଇ ମାଟି ଦୀପଡ଼ା ଦୀପଡ଼ା ମହାପୁରୁ।